हरि। नमो विष्णु नमो विष्णु नमो विष्णु नमो विष्णु। बोलो बाबाजी महाराजनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। हमाचरणनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। श्री युक्तेश्वरनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। जगानन्दनाथाय परम ज्योतिषरूपाय परम पुरुषाय बर्फानी दादाजी महाराजनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। सच्चिदानन्दनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। महर्षि कपिलानन्दनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। वशिष्ठानन्दनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। वेदव्यासनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। निगमानन्दनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। कुटिया बाबानाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। विरजानन्दनाथाय परम ज्योतिषरूपाय परम पुरुषाय ओं श्रीं गुरवे स्वाहा। परम गुरु स्वाहा, परापर गुरु स्वाहा, परमेष्ठ गुरु स्वाहा, लोक गुरु स्वाहा, धर्म गुरु स्वाहा, शिक्षा गुरु स्वाहा, पितृदेवाय स्वाहा, मातृदेव्यै स्वाहा, पितृपुरुषाय स्वाहा। একটু ব্রহ্মানন্দ করবা। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं दन्तागीतं कवटसदृशं तत्तमत्तादिलक्षम् एकं नित्यं विमलमचलं सर्वदा शक्तिभूतं भवातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। वन्देऽहं सच्चिदानन्दं वेदातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं सर्वसमुदितं परात्परं परमध्येयं नित्यमानन्दकारं नित्यं शुद्धं निराभासं निर्विकारं निरञ्जनं नित्यं भूतं चिदानन्दं गुरु ब्रह्मा।